सर्वे मानविभूतिः स्मरन्ति साधवा सर्वे सर्वकार्येषु माधव। ॐ कृष्णवे सच्चिदानन्द घनः कृष्णादि पुरुषः। ॐ हरे कृष्णा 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 हरे हरे, हरे राम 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 हरे हरे। कृष्ण कर्मदेवरं कृष्ण सह सर्वकार्यं कृष्ण का संगुणाधुसमक्षं प्रभु पूजाः कृष्ण रानिस्तस्तुनः अजान्तु बाह्यो। ॐ तमङ्गलं तलवतकृतेः। ॐ हरे कृष्णा कृष्ण कृष्ण हरे हरे, हरे राम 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 हरे हरे। ॐ मङ्गलशान्तिः। ॐ स्वस्ति नः गोविन्द स्वस्ति नः च्युतानन्दः स्वस्ति नः वासुदेवे विष्णुददातो स्वस्ति नो नारायणः नारायणवे स्वस्ति न पद्मनाभः पुरुषोत्तमो ददातु स्वस्ति नो विश्वकर्षणः विश्वस्वरः स्वस्ति नो हुसेकशो हरि ददातु स्वस्ति नो विनोदयो हरिः स्वस्ति नो अञ्जनासुतो हर भगवते ददातु स्वास्थ्य स्वास्थ्य समंगल किशोरः श्री कृष्ण सच्चिदानंद घनः सर्वेश्वरेश्वरे ददातु। करुण शास्त्र कृष्ण सर्वलोकेश्वरः तद्ददाय कृपादि स्वास्थ्य लोकपावनः कृष्णमामेव सर्वत्र स्वास्थ्य कृते समं तदेव सर्वकाष्ठं सर्वविघ्नविनाशनः। ॐ जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर शिवासादि गौर भक्तवृंद। हरे कृष्णा कृष्ण कृष्ण हरे हरे, हरे राम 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 हरे हरे। ॐ पुरुष शास्त्रः। ॐ सहस्रशीर्षा पुरुषः सहस्राख्या सहस्रपा चतुर्विंशतो भूत्वा चतुष्टि दशाङ्गुलम्। ॐ पुरुषं विविधं सर्वं जच भुव जच भव्यं भूतामृतो दशसने जगन्नातिरोहिति एतावान् अस्य महिमा तो गायंसि पुरुषः पादस्य विश्वभूतानि त्रिपादशामृतं दिवि त्रिपादुभौ पुरुषः पादस्य महाभवत्पनः। समस्त हरि बोल हरि बोल। ॐ तस्माद्विरलाजायत विरजाधिपुरुषः। ॐ तस्मात् जगात् सर्वभूतः रुचः समानि जगीरे छन्दांसि जगीरे तस्माद्यदुस्तस्माजायत। ॐ चन्द्रमा मनसो जातश्चक्षुः सूर्यो जायत मुखादेन्द्रस्ताग्निश्च प्राणात् वायुर्जायत हरि बोल। जगदीश।